वेल्कं टु दैवास् दैविकं श्रीषण्मुखदण्डकं श्रीपार्वतीपुत्र मां पाहि वल्लीष त्वत्पादपङ्केजसेवारदोहं त्वदीयां नुतिं देवबाषाघतां कर्तुमारब्धवानस्मि सङ्कल्पसिद्धिं कृतार्थं कुरु भजे त्वां सदानन्दरूपं महानन्ददातारमाद्यं परेशं कलत्रोल्लसत् पार्श्वयुग्मं वरेण्यं विरूपाक्षपुत्रं सुराराद्यमीशं रवीन्दग्निनेत्रं द्विषट्बाहु संशोभितं नारदागस्त्यकन्वा त्रिजाबालिवाल्मीकिव्यासादि सङ्कीर्तितं देवराट्पुत्रिकालिङ्गिताङ्गं वियद्वाहिनीनन्दनं विष्णुरू महोग्रम् उदग्रं सुतीक्षं महादेववक्त्राब्जभानुं पदाम्बोजसेवा समायातभक्तालिसंरक्षणायत्तचित् दिक्पाल ब्रह्मेन्द्रदिक्पालसम्पूत सद्यत्न निर्वर्तितोत्कृष्ट संलब्धरूपं मयूराधिरूढं भवाम्बोधिपोतं गुहं वारिजाक्षं गुरुं सर्वरूपं नतान्नां शरण्यं भुधानां वरेण्य ज्ञानवेद्यं सुविज्ञानवेद्यं परं जगज्जाल निर्माण सम्पालनाहार्यकारं सुराणां वरं सुस्थिरं सुन्दराङ्गं स्वभाक्तान्तरङ्गाज सञ्चारशीलं ं द्विषट्बाहुसङ्ख्यायुतश्रेणि रम्यं महान्तं महापापदावाग्निमेघम् अमोघं प्रसन्नम् अचिन्त्यप्रभावं सुपूजा सुदृप्ता मल्लोककल्पम् अखण्डस्वरूपं सुतेजोमयं दिव्यदेहं भवत्वान्तनाशाय सूर्यं धरोन्मीलिताम्बोजनेत्रं सुरानीकसम्पूजितं लोकशस्तं सुह धृतानेकशस्त्रं निरालम्बमाभा समात्रं परं दाममाद्यन्तहीनं समस्ताहारं सदानन्ददं सर्वसम्पत् दं सर्वरोगपहं भक्तकार्यार्थसम्पादकं शक्तिहस्तं सुतारुण्यलावण्यकारुण्यरूपं सहस्रार्कसङ्काशसौवर्णहारालि संशोभितं षण्मुखं कुण्डलानां विराजत् सुकान्त्यं चित्तेर्कण्डभागै सुसंशोभितं भक् पालं भवानीसुतं देवमीशं कृपावारि कल्लोलभास्वत्कटाक्षं भजे शर्वपुत्रं भजे कार्तिकेयं भजे पार्वतेयं भजे पापनाशं भजे बाहुलेयं भजे साधुपालं भजे सर्परूपं भजे भक् तिलभ्यं भजे रत्नभूषं भजेतारकारिं धरस्मेरवक्तं शिखिस्तं सुरूपं कठिन्यस्तहस्तं कुमारं भजेहं महादेव संसार पङ्काब्धिसम्मग्नमज्ञानिनं पापभूयिष्ट मार्गे चरं पापशीलं पवित्रं कुरुत्वं प्रबोत्वत् कृपावीक्षणैर्मां प्रसीद प्रसीद प्रपन्नार्तिहाराय संसिद्धमां पाहि वल्लीश श्रीदेवसेनेश तुभ्यं नमो देवदेवेश सर्वेश सर्वात्मकं सर्वरूपं परं त्वां भजेहं भजेहं भजेहम् इति श्रीषण्मुखदण्डकम्